विश्वासनपत्राय नमः। अधिपतये विष्णवे नमः। संप्रजाने जाग्रतगुर्जी नमः। ओम उदिष्ट पुरुषिकिं सवेति भयं मे समीपस्थितं यदि शक्यमशक्यमहं तं दुर्गे भगवति समय स्वाहा। भूर्भुवः स्वाहा। जगज्जननी जाग्रतगौरी दिव्यै आसनं नमः। आसनं नमः। आसनं नमः। आसने पद्ममुद्रा दर्शये परिधारं च दत्त्वा मुखपञ्चनं वस्त्रं प्रदर्शयामि। गन्धेन करधुष्टिविधाय वामे घण्टां प्रभाते प्रार्थनापूर्वकं नमस्करोमि। स्वागतार्थपुष्पमुपचारिमं देवीं गृहाणं परमेश्वरी मया निमित्तं भगत्या भक्तकल्याणहेतवे भगवती जागृतगुरुजेश स्वागतार्थ अर्चनपुष्पं समर्पयामि। स्वागतं गृहीत्वा ओम उदिष्ट पुरुषिकिं सपेशि भयं मे समीपस्थितं यदि शक्यमशक्यमहं दुर्गे भगवती समये स्वागतं नमः। स्वागतं मुद्रा प्रदर्श्य परिधारं च दत्त्वा मुखवञ्चनवस्त्रं प्रदर्शयामि। गन्धेन करदृष्टिविधाय वामि घण्टां प्रभातपूर्वकं नमस्करोमि। ततो दिव्याः पादासनं द्वयपादुकं स्थापयित्वा उदिष्ट पुरुषिकिं सपेशि भयं मे समीपस्थितं शक्यमशक्यं दुर्गे भगवती समस्य द्वै पादुकां दद्याः। तदुपरि ॐ भूर्भुवस्व बिल्वदन्तकाष्ठं निवेदयामि। ॐ भूर्भुवस्व उदिष्ट पुरुषिकिं सपेशि भयं मे समीपस्थितं शक्यमशक्यं दुर्गे भगवती समस्य दिव्याः बिल्वदन्तकाष्ठं समर्पयामि। ततः आचमनीयं स्वधासन स्वागत पाद्यार्थे पुष्पमुपचारिमं देवीं गृहाणं परमेश्वरी मया निवेदितं भगत्या भक्तकल्याण हेतु जगज्जननी सह पाद्यार्थे अर्चने पुष्पं समर्पयामि। पद्यपात्राय नमः। ॐ उदिष्ट पुरुषिकिं सपेशि भयं मे समीपस्थितं यदि शक्यमशक्यं भगवती समये जगज्जननी पादयो पाद्यं नमः। पाद्यं नमः। पाद्यं नमः। पाद्यमुद्रां प्रदर्श्य परिधारं दत्त्वा मुखवञ्चनवस्त्रं प्रदर्शयामि। गन्धेन करदृष्टिविधाय वामे घण्टां प्रार्थनापूर्वकं नमस्करोमि। पाद्य अर्घ्यार्थपुष्पोपचारिणं देवीं गृहाणं परमेश्वरी मया निवेदितं भगत्या भगवत्कल्याणहेतवे भवस्व भगवती अर्घ्य पुष्पं समर्पयामि। अर्घ्यपात्रं च गृहीत्वा ओम उदिष्ट पुरुषिकिं सपेशि भयं मे समीपस्थितं अर्घ्यं स्वार्घ्यं स्वार्घ्यं स्वार्घ्यमुद्रा प्रदर्श्य वारिधारं च दत्त्वा मुखवञ्चनवस्त्रं प्रदर्शयामि। गन्धेन करदृष्टिविधाय वामि घण्टा प्रभाते प्रार्थनापूर्वकं नमस्करोमि। पाद्यार्घ्याचमनार्थे पुष्पमुपचारिमं देवीं गृहाणं परमेश्वरी मया निमित्तं भक्त्या भक्तकल्याणहेतवे भूर्भुवस्वाचमनार्थे अर्चने पुष्पं समर्पयामि। आचमनपात्रं च गृहीत्वा ओम उदिष्ट पुरुषिकिं सपेशि भयं मे समीपस्थितं शक्यमशक्यं आचमनीयं सुधा आचमनमुद्रा प्रदर्श्य परिधारं च दत्त्वा मुखवञ्चनं वस्त्रं प्रदर्शयामि। गन्धेन करदृष्टिविधाय वामि घण्टा प्रभाते प्रार्थनापूर्वकं नमस्करोमि। वद मधुपर्कार्थपुष्पमुपचारिमं देवीं गृहाणं परमेश्वरी मया निवेदितं भगत्या भक्तकल्याणते भगवती सह मधुपर्कार्थे अर्चनपुष्पं समर्पयामि। मधुपर्कं पत्रं च गृहीत्वा ओम उदिष्ट पुरुषिकिं सपेशि भयं मे समीपस्थितं यदि शक्यमशक्यमहं दुर्गे भगवती समये स्वाहा जाग्रतगुरुजेश मधुपर्कं सुधा मधुपर्कं सुधा मधुपर्कं सुधा मधुपर्कं मुद्रां प्रदर्श्य परिधारं च दत्त्वा मुखवञ्चनं वस्त्रं प्रदर्शयामि। गन्धेन करदृष्टिविधाय वामि घण्टां प्रभाते प्रार्थनापूर्वकं नमस्करोमि। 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 ॐ भूर्भुवः स्वः ततः पुनराचमनार्थे पुष्पमुपचारिमं देवीं गृहाणं परमेश्वरी मया निवेदितं भगत्या भक्तकल्याणहेतवे जगज्जननी एषा पुनराचमनार्थे अर्चनपुष्पं समर्पयामि। पुनराचमनं पत्रं गृहीत्वा मम उदिष्ट पुरुषिकिं सपेशि भयं मे समीपस्थितं भगवती समये जगज्जननी जाग्रतगुरुजी पुनराचमनीयं सदाचमनमुद्रा प्रदर्श्य परिधारं च दत्त्वा मुखवञ्चनवस्त्रं प्रदर्शयामि। गन्धेन करदृष्टिविधाय वामि घण्टा प्रभाते प्रार्थनापूर्वकं नमस्करोमि। ततोः स्नानार्थे पुष्पमुपचारिमं देवीं गृहाणं परमेश्वरी मया निवेदितं भगत्या भक्तकल्याणहेतवे जगज्जननी जाग्रतगुरुजी स्नानार्थे अर्चनपुष्पं समर्पयामि। स्नानादौ हरिद्रादितैलं निरञ्जयित्वा ॐ कोशीकतमसी कस्मै त्वा कायत्वा सुशोकसन्त सुमङ्गलसत्यराजनं महञ्जनादयं सुकृत्यता पुरुषा पुरुगन्धसममवतुमदाय रसच्युतहमतिजशुक्रमस्य व्रतमसि धावनमसि प्रियं देवानं मनाधुष्टं देवं जनमसि जगज्जननी जागृतगुरुजी हरिद्रादिलेपयित्वा ततः पञ्चामृतेन स्नानं कृत्वा ॐ गञ्जनस्य सरस्वतीमति जन्ति सर्वोदरसरस्वती ओ देवी भवसरि शुद्धोदरं मातै भारति गङ्गा यमुना च सरस्वती सरविगण्डी पुण्यासदगङ्गा गौरी भगवती स्तवादाय सर्वे वन्दामि तथा एते सुमासं भगवा गङ्गारे स्नापयन्तु ते ॐ भूर्भुवः स्वः सुगच्छामि दुर्गाय सर्वजामान् अत्र वेदावसमाप्रतिज्ञा ॐ जातवेदसुमवामरवेदादिवेदसंदृष्णानि देव सिन्धुधृता अग्नि। ओम भूर्भुवः स्वः जगज्जननी स्नानं समर्पयामि ततोः सुत्स्तवस्त्रीणां वञ्चयित्वा प्रदर्श्य परिधानं दत्त्वा मुखवञ्चनवस्त्रं प्रदर्शयामि गन्धीनं करदृष्टिविधाय वामि घण्टा प्रभातपूर्वकं नमस्करोमि ततः स्नानवस्त्रार्थपुष्पम् उपचारिणं देवीं गृहाणं परमेश्वरी मया निवेदितं भक्त्या भक्तकल्याणहेतवे जगज्जननी जागृतगुरुजेशः वस्त्रार्थर्चने पुष्पं समर्पयामि वस्त्रपात्रं च गृहीत्वा ओम उदिष्टपुरुषिकिं सवेशि भयं समीपासितं शक्यमशक्यमं दुर्गे भगवति समयस्वहा जगज्जननी जागृतगुरुजी एष वस्त्रं समर्पयामि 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 वस्त्रमुद्रा प्रदर्श्य परिधानं दत्त्वा मुखवञ्चनं वस्त्रं प्रदर्शयामि गन्धेनं करदृष्टिविधाय वामि घण्टां स्नापूर्वकं नमस्करोमि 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 ततः गुरुवस्तु नानाविधाभूषणार्थ्यर्चने पुष्पं उपचारिणं देवी गृहाणं परमेश्वरी मया निमित्तं भगत्या भगतकल्याण हेतु जगज्जननी जागृतगुरुजिव्येषः भूषणार्थ्यर्चने पुष्पं समर्पयामि आभूषणपात्रं च गृहीत्वा ओम उदिष्टपुरुषि एं सवेशि भयं समीपासितं शक्यमशक्यमं दुर्गे भगवति समयस्वा जगज्जननी जागृतगुरुजी नानाविधाभूषणं समर्पयामि केशमाजनि समर्पयामि नानालङ्कार समर्पयामि समर्पयामि उदिष्टपुरुषिकिं सवेशि भयं समीपासितं शक्यमशक्यमं दुर्गे भगवति समयस्वा जगज्जननी जागृतगुरुजी सिन्दूरं निवेदयामि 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 अवदर्श्य परिधानं दत्त्वा मुखवञ्चनवस्त्रं प्रदर्शयामि गन्धेन करदृष्टिविधाय वामघण्टां प्रभातपूर्वकं नमस्करोमि ॐ रोषिदिव्यानन्दयनाभिरामं कस्तूरिकागन्धमयेन युक्तं विभिन्नपुष्पैरनिधावमानं दिव्यार्चने श्रीकुर्मावकीर्ण भगवती जागृतगुरुजी नमो नमः गन्धार्थपुष्पं उपचारिणं देवीं गृहाणं परमेश्वरी मया निमित्तं भक्त्या भक्तकल्याणहेतु जगज्जननी गन्धार्थी अर्चने पुष्पं समर्पयामि गन्धपात्रं च गृहीत्वा ॐ उदिष्टपुरुषिकिं सवेशि भयं समुपस्थितं शक्यमशक्यं दुर्गे भगवति समयस्वहा जगज्जननी जागृतगुरुदिव्ये हृदि गन्धं नम गन्धं विलेपयामि विलेपयामि विलेपयामि। गन्धविधाय वामि घण्टां प्रभातप्रार्थनापूर्वकं नमस्करोमि पुष्पार्थपुष्पम् उपचारिणं देवीं गृहाणं परमेश्वरी मया निवेदितं भक्त्या भक्तकल्याणहेतु जगज्जननी जागृतगुरुजेशः पुष्पार्थ्यर्चने पुष्पं समर्पयामि पुष्पपात्रं च गृहीत्वा मोदिष्टपुरुषिकिं सवेशि भयं समीपस्थितं शक्यमशक्यमं दुर्गे भगवति समयस्वा जगज्जननी जागृतगुरुजी एष दिशाखबिल्वदलं समर्पयामि नानाजातीयपुष्पं च समर्पयामि समर्पयामि समर्पयामि। परिधानं दत्त्वा मुखबन्धनवस्त्रं प्रदर्शयामि गन्धेन करदृष्टिविधाय वामि घण्टां प्रभादये प्रार्थनापूर्वकं नमस्करोमि ॐ भूर्भुवः स्वः सविन्मया परादेवी परामृतरसप्रिय देवी परिवारार्चनाय मे जगज्जननी जागृतगुरुजी नमो नमः समस्त अङ्गदेवताभ्यो नमः सर्वपुत्राधिगन्धागतपुष्पं समर्पयामि भूर्भुवः स्वः ओम उदिष्टपुरुषहृदयाय नमः सवेशि सत्यमसत्यं सकवचकवचाय ओम भूर्भुवः फडां भूर्भुवः स्वः स्वाहा करिष्यमित्रात्रयाय षडं भूर्भुवः स्वः उदिष्टपुरुषिकिं सवेशि भयं समीपस्थितं सत्यमसत्यं दुर्गे भगवः समय स्वाहा समस्त अङ्गदेवताभ्यो द्वितीयामरणे मनोराध्याय नमः दुर्गायै नमः भद्राय नमः भद्रकल्यै नमः धमकर्जी नमः ओम तृतीयावरणं भूर्भुवः स्वाहा सपापाय नमः बाणाय नमः पाशाय नमः चक्राय नमः त्रिशूलाय नमः दण्डाय नमः ओम भूर्भुवः तृतीयावरणं भूर्भुवः स्वाहा ओम ब्रह्मे नमः माहेश्वरी नमः कुमारी नमः वैष्णवी नमः वराहे नमः चामुण्डाय नमः वैष्णवी नमः इन्द्राण्डी नमः महालक्ष्मी नमः ओम भूर्भुवः चतुर्थावरणं इन्द्राय नमः अग्नये नमः जवाय नमः नृते नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः महालक्ष्मी नमः ओम भूर्भुवः सनन्ताय नमः भूर्भुवः स्ववज्रादेभ्यो नमः मध्यवज्रपदष्टाय धाय महासिंहाय फट् स्वाहा ओम वज्रमखादष्टाय धाय महासिंहाय नमो नमः अभीष्टसिद्धिमे देवी शरणागतवत्सल भक्त्या समर्पयतुभ्यं समस्तवर्णार्थ सर्वावर्णपदाभ्यः नमो नमः नमो नमः नमो नमः धूपाय नमः धूपार्चनपुष्पं गृहीत्वा उपचारिणं देवीं गृहाणं परमेश्वरी मया निवेदितं भक्त्या भक्तकल्याणहेतु जगज्जननी जागृतगुरुजी समर्पयामि धूपपात्रं च गृहीत्वा ॐ भूर्भुवः स्वः वनस्पतिरसत्पन्नो। आचमनीयं स्वधारूपमुद्रापदर्श्य परिधानं च दत्त्वा मुखवञ्चनवस्त्रं प्रदर्शयामि गन्धेन करदृष्टिविधाय वामि घण्टां प्रभाते नमस्करोमि दीपाय नमः। दीपार्चनपुष्पं गृहीत्वा उमोपचारिणं देवी गृहाण परमेश्वरी मया निवेदितं भक्त्या भक्तकल्याणाय जगज्जननी कृतकृतपुष्पं समर्पयामि। दीपपात्रं च गृहीत्वा शिवदानवगुण्ढैर्महामुद्रया परधिकरणाय गन्धेन करदृष्टिविधाय वामि घण्टां प्रभाते नमस्करोमि। नैवेद्याय नमः। नैवेद्यार्चने पुष्पं गृहीत्वा उपचारिणं देवीं गृहाणं महाकाली महालक्ष्मी महासरस्वती गुणातीतायै जगज्जननी कामदेवताय स्वाहा। अमृतवस्त्रणवशिष्वधा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय भक्त्या भक्तकल्याणाय जगज्जननी वन्दने पुष्पं समर्पयामि। वन्दनं पात्रं च गृहीत्वा जगज्जननी जाग्रतगौरी दिव्यै नमो नमः।